ब्राह्ममुहूर्तकाले यष्टि जपन् सिञ्चेत् सदा पुरुषसूक्तबलेन सर्वे तत्र एकः पुरुषः किमपि गच्छन्नस्ति, किमपि कुट्टयञ्च अस्ति, किञ्चित् चित्रं तत्र गज इव चित्रं तत्र दृश्यते। तत्समीपे एकः बालकः किञ्चित् काष्ठं स्वीकृत्य गच्छति। पुरुषसूक्तबलेन सर्वे व्याकरणसूत्रं वर्तते किल, केवलं संस्कृतभाषायाः अथवा कन्नड इंग्लिश् सर्वस्य कृते भवति। तत्र आने काल सीक् सर्वस्य इति वर्तते। आने काल इति कन्नड मध्ये आने काल, सीक् इति इंग्लिश् मध्ये वर्तते, सर्वस्य इति संस्कृतभाषायां वर्तते। अतः व्याकरणसूत्रं त्रिभाषासूत्रम् इति भावना भवति। एवं सत्यं वा? सूत्रस्य लक्षणं किम् इति तत्र वादविवादः कृतः। अल्पाक्षरत्वम् अङ्गीक्रियते, अल्पाक्षरं किमपि भवति। अतः सूत्रलक्षणस्य पुनः लक्षणमेकं तत्र विश्वतोमुखत्वं दत्तं। विश्वतोमुखत्वं नाम किम् इत्येव पण्डितानां विमर्शः। एकस्य सूत्रस्य अन्यत्रापि यदि तस्य समाहारः क्रियते विश्वतोमुखत्वं प्रदर्श्यते। आनेकाल शीक् सर्वस्य इति स्वातन्त्र्यात् पूर्वं सर्वेषाम् आनेकाल रोगः रुजिनम् आसीत्। अस्य संस्कृतसूत्रेण तेषां परिहारः कृतः। इदानीं पाणिनिसूत्रस्यापि विश्वतोमुखत्वम् आनीतं स्वामिपादैः भाषान्तररीत्या। अर्धघण्टे ಒಂದು ಗಂಟೆ स्वामिपादाः गच्छन्ति इति वदन्ति, मास्तु इति मया उच्यते। सर्वैरपि सत्यमिति करताडनेन अप्रस्तुत गमनम् इदानीम्, अतः गमनमपि इदानीम् अप्रस्तुतमेव क्रियते। कार्यार्थं गम्यते। तत्पूर्वम् अस्मत्शिष्यस्य रामनाथाचार्य महोदयस्य अयं कार्यक्रमः अतीव रिलेवेण्ट् इति अस्माकं भावना वर्तते। इदानीं सर्वत्र यदि सेल्फोन् आगतं तदानीं सर्वेपि शतावधानिनः अवश्यं भवितव्याः। तत्र ड्रैविङ्ग् मध्ये फ़ोन् क्रियते, हार्न् क्रियते, एवं सर्वत्र एकस्मिन्नेव क्षणे अनेककार्यं कर्तव्यं भवति। अतः सर्वेपि जनाः शतावधानिनः अवश्यं भवितव्याः। तद्दृष्ट्या एतादृशः कार्यक्रमः सर्वेषां जनानां स्फूर्तिदानार्थं शतावधानकार्यक्रमः अस्मिन् सम्मेलनमध्ये आयोजितः वर्तते। सम्मेलनस्य मुख्यः आशयः पुरातनानां जनानां प्रतिभा ज्ञानदृष्टिः यादृशी आसीत् इति प्रदर्शनं। तादृशप्रदर्शन अङ्गतया शतावधान पूर्वेषां प्रतिभा यावदासीत् इति प्रदर्शनमपि एतादृशसम्मेलनस्य मुख्य आशये घटितः वर्तते इति अस्माकम् आशयः वर्तते। तदनुसारेण रामनाथाचार्य महोदयः पूर्व आर्ष बौद्धिकसम्पदः अत्र प्रतिनिधिः इति अस्माभिः चिन्त्यते। तस्य बुद्धिशक्तिः पुनः प्रवर्धतां। धियो यो न प्रचोदयात् इति गायत्री मंत्र जपेन ईदृशी शक्तिः तस्य आगता इति अस्माभिः मन्यते। अतः तादृश रामनाथ महोदयस्य विशेषरूपेण
गायत्री अनुग्रहः भवतु। हृस्तनारायणस्य अनुग्रहः भवतु। एतादृशी प्रतिभा पुनः पुनः प्रवर्धतामिति आशास्य अहं सक्रियतया अप्रस्तुतकार्यं करोमि। प्रश्नस्य अनुत्तराः वयं किमपि न ब्रूमः, महान्तः एव अत्र उत्तरदायिनः भवेयुरिति मत्वा स्वामिपादानां कृते किमपि न वदामि। कृष्णवर्णस्य पुष्पमेकं। महाज्ञानी एकः जले मग्नः भारतं मन्ये मत्स्यरूपः डीकोडिंग यष्टि जपन् वाङ् नियतश्च सन्धौ यष्टि आगतः ब्रह्मचारी आगतः यष्टि जपन् वाङ् नियतश्च सन्धौ सन्धौ वेलायां सन्धिकाले सिञ्चेत् अनेन पुरुषसूक्तेन सिञ्चेत् इत्यनेन सरोवरस्नानं तत्र विहितम्। इदानीं शैत्यकालः वर्तते इति तस्य आलस्यं मा भूदिति हेतोः सिञ्चे शब्देन मग्नस्नान निमग्न अप्सु निमग्नस्तन् स्नानं कुर्यादिति विधानं कृतम्। अन्तिमचरणं तावत् जलशब्देन युज्यते। अनन्तरं वेदान्त चित्रं प्रदर्श्यतां स्वामि। पतिता तथा आगता वनिता तत्र दर्पणे पतिता तथा विस्मिता दर्शने भीता विस्मिता दर्शने भीता विहिता दर्पणेन विहिता नैकता तथा आगता वनिता तत्र दर्पणे पतिता तथा विस्मिता दर्शने भीता दर्पणे नैकता कृता। तदेव दर्पणे नैकता कृता। प्रतिबिम्बदर्शनदर्पणे एकता नास्ति, नैकता यत्किमपि तत्र प्रदर्श्यते। अतः दर्पणे नैकता कृता, अत एव सा भीता विस्मिता च। बिम्बप्रतिबिम्बयोः ऐक्यं नास्ति तत्र, यतोहि दर्पणे एव ऐक्यता नास्ति इत्येव तस्य कारणम्। अत्र वर्तते नास्ति खलु, प्रतिबिम्बभेदः नास्ति, उपाधिनित्यत्वं वर्तते जीवपरमात्मनोर्मध्ये। तत्र जीवस्य परमात्मनः सादृश्यं वर्तते एव, उपाधिवैशिष्ट्यादेव तत्र वैशिष्ट्यं। अत्र बिम्बे एव प्रतिबिम्बः, अत्र बिम्ब प्रतिबिम्बयोः ऐक्यं वर्तते अत्र, अतः अत्र उपादेरेव वैशिष्ट्यं। फस्ट रो फोर्थ कॉल 7 7 प्रथमपङ्क्तौ चतुर्थ प्रकोष्ठे भगवत
भगवद्गीतायां कृष्णेन कर्मयोगः भक्तियोगः ज्ञानयोगः इत्येवं योगत्रयं निरूपितं वर्तते इति शृणुमः। परन्तु एतन्न युक्तमेव भाति। यतोहि अन्ते सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज इत्येवं शरणागतियोगः प्रतिपादितो वर्तते। अतः कर्मयोगः शरणागतियोगः ज्ञानयोगः इत्येतत् त्रयमेव अत्र प्रतिपादितमस्ति इति वक्तव्यम् अस्ति खलु। महान् सन्तोषः। सर्वधर्मान् परित्यज्य अस्मिन् श्लोकविषये प्रश्नः तावदेव। तत्र सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज इत्यस्य अर्थः सर्वहिंसायां धातुः। हिंसाधर्मान् विहाय भयोत्पादनं विहाय मामेकं शरणं व्रज अहं त्वा सर्वभावेभ्यः मोक्षयिष्यामि मा शुचः इति कृष्णेन तत्र आश्वासना दत्ता इत्यतः सर्वधर्मान् इत्यस्य अर्थः अन्यान्यधर्मान् परित्यज्य एव नैव अर्थः। हिंसाधर्म अहिंसा परमो धर्मः। हिंसाधर्मान् विहाय मामगच्छतु। स्वहिंसाश्च मास्तु। कठिनतपसा कर्मकरणेन स्वहिंसा भवति, तन्मास्तु। अतः भक्तियोगः कर्मयोगः ज्ञानयोगश्च अत्र एकीकृतः। हिंसां विहाय सर्वधर्मान् परित्यज्य हिंसान् विहाय योगः करणीयः इत्यस्य अर्थः। अपूर्वोऽयमर्थः कृतः। नैव सर्वधर्मान् इत्यस्य अर्थः हिंसाधर्मान् इत्येव अर्थः। अन्यधर्मान् परित्यागे तत्र नास्ति अवकाशः। धर्म इत्यस्य अर्थः कर्म इत्येव, मियर् एक्शन्। धर्मस्य नाम सद्वा असद्वा, सद्धर्म असद्धर्म। सर्वभावान् परित्यज्य इति नास्ति तत्र श्लोकः तथा नास्ति। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज। धर्मशब्दस्य अर्थः कर्म इत्येव अर्थः। कर्मस्तु उभयमपि भवति, साधुर्वा साधुवा। सर्वधर्मान् इत्यस्य सर्वकर्मणः त्यागः नोक्तः तत्र। केवलं हिंसाधर्मान् विहाय इत्येव अर्थः करणीय एव। अन्यथा कथम् अर्जुनेन तत्र क्रियते बाणप्रहारः? उभयं वा एकं भवतु। एकः प्रहारः करोति अन्यस्य कृते। नयनं तृतीयपङ्क्तौ तृतीयप्रकोष्ठः। उक्तं मया नैव। तृतीयपङ्क्तौ तृतीयं मूरರಲ್ಲಿ ಮೂರು। कृतं वा नैव? टु नाट् फोर् वेदान्त नैव? तृतीये नैव तृतीये स्थितौ नैव मास्तु इदं
एकम् उक्तं खलु अष्ट अन्तिमे द्वादशे एकम् एकं न उल्लिखितम् अष्ट भवतु तृतीये अष्ट उक्तं मया तावदेव उक्तं पूर्वमेव अष्ट इति अष्ट नास्ति अन्यत् लिखितं वा ओहो अष्ट भवति इदानीम् अन्यत् पुनः वक्ष्यामि इदानीम् अष्ट लिखतु हां अಳಿಸಿದ್ದು 8 3 8 3 द्विङ्के ग्रहे न उल्लिखितं द्वितीये तावत् 209 वर्तते ಎರಡನೇ ಕ್ವಶ್ಚನ್ 209 2 7 ಅಂದು 8 ಮಾತ್ರ ಪಾಪ ಸರಿ 8 1 ಸರಿ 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 2 8 1 ಬೋರ್ಡ್ ಸರಿ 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 ನೀವು ನಿಶ್ಚಿತ ಬರಬೇಕು ಸರಿ ಸರಿ ಅನಿತ ದ್ವೆಂಕೆ ಗ್ರಹೆ 209 208 ಮೂರನೇ ಸಾಲು ಒಂದು ಪಾಡು 200 ಪಾಡು ಬೆತ್ತಿಗೆ ಪಾಡಿ ವಿಜ್ಞಾ ವೇದಾಂತೇಷು ಪುರಾತನಾಃ ಪ್ರವಿಲಸತ್ತರ್ಕಾಗಮೇ ಪಂಡಿತಾಃ 420 ಟೋಟಲ್ 420 not only 8 there is only 8 yeah वेदांतेषु पुरातनाः प्रविलसत्तर्कागमे पंडिताः नित्यं सूर्यगतौ निबद्धहृदयाः गायत्री मंत्रान्तरैः तो वदन्ति विषयान् आगत्य गत्वा स्वर्गमतो वदन्ति विषयान् आगत्य गत्वा स्वर्गमतो वदन्ति विषयान् आगत्य परशुः वर्तते छत्रं वर्तते नीलछत्रं वर्तते पुष्पकुण्डमध्ये वल्ली कार्यानं मंत्राः तत्र उल्लिखिताः किमपि विमके लिखितं तत्र तत् तेन न पठितं तत्र मन्त्राः वर्तन्ते ओम सद्गमय ओम शान्तिः इत्यादिकं मन्त्राः तत्र लिखिताः मया चित्रं लेखनीयं कृतं तत् मन्त्राः तत्र उट्टङ्किताश्च व्यासपीठं विराजते
इदानीं समस्या पूरिता। वेदान्तेषु पुरातनाः ये अद्यतनाः न, वेदान्तेषु पुरातनाः प्रविलसत्तर्कागमे पण्डिताः ते तर्कज्ञाने निपुणाः। आगमो नाम तन्त्रान्तरं, तन्त्रविषयः। तर्कतन्त्रे वेदान्तेषु पुरातना इत्यत्र वेदान्त आगमः आगतः। तर्कागमे पण्डिताः ते। अतः तान्त्रिकप्रक्रियेण स्वर्गं गमिष्यन्ति ते। वसिष्ठविश्वामित्रादयः अत्रत्याः तत्र गतवन्तः। नित्यं सूर्यगतौ निबद्धहृदयाः। प्रतिदिनं तावत् कदा सूर्यः आगच्छति पुनः गच्छति इति तत्र निबद्धहृदयाः गायत्रीमन्त्रान्तरैः। यतोहि गायत्रीमन्त्रेण ते सूर्यमपि दृष्टवन्तः। एकक्षणवारं जमदग्निना सूर्योऽपि तत्र सन्धितः बाणप्रहारार्थं। वसिष्ठमहोदयः तत्र गत्वा तपतीं प्रति कुरु राजविषये वाग्वादं कृतवान् च। अतः गत्वा स्वर्गमतो तत्र विषयान् संकर्त्य आगत्य लोकान्तरे वदन्ति। गत्वा स्वर्गमतो वदन्ति विषयान् लोकान्तरे। अत्र आगत्य ते विषयान् वदन्ति। अतः विज्ञानं श्रुतिबाधितम्। इदानीं श्रुत्या तावत् सूर्यः न गच्छति, तत्र इतरेषां चलनं श्रूयते, किन्तु श्रुतौ तावत् आसत्येन च सावर्तमानो इति सूर्य उदेति उद्यन्नस्तमितौ इत्यादि श्रुतिषु सूर्यः उदयः, सूर्यस्य गमनशक्तिः, योजनान्तरप्रक्रमं तथा अस्तश्च श्रूयते। एतावदेव गमनं तु श्रूयते। अतः विज्ञानं श्रुतिबाधितं खलु महत् कल्याणकृत् साम्प्रतं। वयं इदानीं गायत्रीमन्त्रेण प्रतिनित्यं सूर्याराधनं कुर्मः। अतः विज्ञानं श्रुतिबाधितमेव साम्प्रतं। न कोऽपि प्रश्नः पृष्टः मया इति कथमिव न अप्रस्तुतत्वं? पृच्छतां यथा वा वारलोपः मासलोपः इत्यादि अधिकमासः इति प्रश्नोऽयं कथमिव न अधिकसंवत्सरः इति कथमिव न इति अधिकमासः अधिकपक्षः इति श्रुतं। सर्वदा अधिकसंवत्सरः आगच्छत्येव। कथमिव? संवत्सरो नाम नैव चित्रमेव प्रदर्श्यते। मया संख्या उच्यते मास्तु 93 यदि चित्रप्रदर्शे संख्या अपि वक्तुं शक्यते, अथापि भवतु केलाय भवति। हयग्रीवः अधिकवत्सरः वक्ष्यामि तावत्। शून्यं ओ संख्या वक्तव्या। द्विचत्वारिंशत्। श्रीमान् वर्तते तत्र। श्रीमान् तस्य अधिकम् वर्तते। श्रीमान् इति लिखितं तत्र। श्रीमान् इति लक्ष्मीपतिः सः श्रीमान्। संवत्सरः इति नाम, संवत्सरस्य नाम एतद् भवति। सूर्यस्य गतिरेव संवत्सर इति, चन्द्रस्य गतिः वत्सर इति। सर्वैः वत्सरः चैत्रमासारम्भे युगादिरिति कृत्वा आश्रियते, आरभ्यते च। किन्तु संवत्सर इति कथ्यते। चैत्रयुगादिराचर्यते, वत्सरः भवति तदानीं करवत्सरे अथवा इदानीं विकृतिवत्सरे इति पठनीयं। ये चैत्रयुगादि पर्व कुर्वन्ति तैः विकृतिवत्सरे इत्येव सङ्कल्पे वक्तुं शक्यते। किन्तु विकृतिसंवत्सरे इति सः कथयति, तदानीं किं क्रियते? संवत्सरस्य लोपः करोति। तत्र अधिकसंवत्सरः तत्र आगच्छति। वत्सरात् संवत्सरपर्यन्तं, चैत्रयुगादितः मेषसङ्क्रान्तिपर्यन्तं यत् कालः वर्तते सः अधिकसंवत्सरः।
अधिकसंवत्सरः ज्ञातः खलु. First row, first one. फस्ट् Yeah. ಟು ನಾಟ್ ಟು ಹಾಕಿ ಆಗಿದೆ. 202 ಹಾಕಿ ಮಾರಿದ 202 ಹಾಕಿ 9 ಹಿಂದಿ. टू नाट टू इति 202 209 27 आहत्य 420 प्रथमपङ्क्तौ. मास्तु निषेधो मास्तु, अन्तिमचरणे निषेधो मास्तु. मया केवलं क्रियते तत् सुलभं भवति. सर्वेषां तत्र निषेधाक्षरमध्ये अन्तिमचरणं तावत् अवधानानां कृते एव भवति. निषेधोपि भवितुं शक्यते. इदानीं तत्र ओहो अत्र तु पादत्रयं पूरितम्. आनपूर्भव विश्वात्मन् कालिके सुपदं कुरु विप्रपूर्णगुणाराध्य प्रदर्शय पतः सदा. प्रदर्शय पतः सदा. विप्र अत्र प्रथमपङ्क्तौ आनपूर्भव विश्वात्मन् इति भगवन्त कृते प्रार्थना कृता. पूरितो भव इति आनपूर्भव विश्वात्मन्. द्वितीयचरणे कालिके सुपदं कुरु इति लक्ष्मी प्रार्थना कृता. तृतीयचरणौ विप्र इति वेदप्रवचनात् विप्रः. अत्रत्य विप्रः महान् विप्रः आचार्यमध्वः. विप्र पूर्णगुण आराध्य इति तं प्रार्थ्य मम प्रदर्शय पतः सदा. दारि तोरिसु नीनु मां कृते यत्र गमनीयमिति एकवारं प्रदर्शयतु इति प्रार्थना क्रियते. प्रारम्भश्लोके निषेधस्तवनेन महान् सन्तोषः शुक्लमहोदयानां कृते. पुनः नमनम् अर्पयामि. चित्रसोजप्पनान तडोण्ड मूजि पापाव. 4th row, first one. 4th first. चत्वारि 4th first. 4 चतुर्थपङ्क्तौ प्रथमः चत्वारि. One item is completed, that is composing the verse facing the deletion of the next letter. That verse is completed by him. Complete. स्मृत्वा घटं ब्राह्ममुहूर्तकाले सिञ्चेत् सदा पुरुषसूक्तबलेन सर्वः जपन् यष्टि जपन् वाङ् नियतश्च सन्धौ यष्टि जपन् वाङ् नियतश्च सन्धौ. जलं मनः श्रीः जलं मनः सर्व
सर्वचिदाविभावयन् जलं मनः सर्वचिदाविभावयन् जलं मनः सर्वचिदाविभावयन् जलं नाम लडयोरभेदः जडं जलं मनः जडं मनः सर्वचिदा यद् जडरूपेण वर्तते मनः तत् चिदा विभावयन् चिद्रूपेण कर्तुं सः विशेषतया भावयति गुरुं भावयति देवं भावयति सरस्वतीम् अक्षरञ्च भावयति अध्ययनेन चित् करोति यद् जडं वर्तते मनः तत्र चिदाकारेण तस्य परिणामो नाम चित्पूर्णेन ज्ञानपूर्णेन चिन्नाम ज्ञानं ज्ञानसामीप्येन अथवा ज्ञानसाक्षात्कारेण सः जडं मनः चित् करोति जडमनस्य चिदाकरणं तु अपूर्वोऽयमलङ्कारः Second row, first one. द्वितीयपङ्क्तौ Prathama. प्रथमः षट्